श्री शिवकवचस्तोत्रम्। अस्य श्री शिवकवचस्तोत्र महामन्त्रस्य ऋषभयोगीश्वर ऋषिः अनुष्टुप् छन्दः श्री सांब सदाशिवो देवता। ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकम्। श्री सांब सदाशिव प्रीत्यर्थे शिवकवचस्तोत्र जपे विनियोगः। अथ करन्यासः। ॐ नमो भगवते ज्वलज्ज्वालामालिने। ॐ ह्रां सर्वज्ञशक्तिधाम्ने ईशानात्मने अङ्गुष्ठाभ्यां नमः। ॐ नमो भगवते ज्वलज्ज्वालामालिने। ॐ नं ह्रीं नित्यतृप्तिधाम्ने तत्पुरुषात्मने तर्जनीभ्यां नमः। ॐ नमो भगवते ज्वलज्ज्वालामालिने। ॐ मं ऋं अनादिबोधशक्तिधाम्ने अघोरात्मने मध्यमाभ्यां नमः। ॐ नमो भगवते ज्वलज्ज्वालामालिने। ॐ शिं रैं स्वतन्त्रशक्तिधाम्ने वामदेवात्मने अनामिकाभ्यां नमः। ॐ नमो भगवते ज्वलज्ज्वालामालिने। ॐ वां रौं नित्यमलुप्तशक्तिधाम्ने सद्योजातात्मने कनिष्ठिकाभ्यां नमः। ॐ नमो भगवते ज्वलज्ज्वालामालिने। ॐ यं रः अनन्तशक्तिधाम्ने सर्वात्मने करतलकरपृष्ठाभ्यां नमः। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् वज्रदंष्ट्रं त्रिनयनं कालकण्ठमरिन्दमम् सहस्रकरमत्युग्रं वन्दे शम्भुमुमापतिम्। अथापरं सर्वपुराणगुह्यं निःशेषपापौघहरं पवित्रं जयप्रदं सर्वविपत्प्रमोचनं वक्ष्यामि शैवं कवचं हितायते। ऋषभ उवाच नमस्कृत्वा महादेवं विश्वव्यापिनमीश्वरं वक्ष्ये शिवमयं वर्म सर्वरक्षाकरं नृणाम्। शुचौ देशे समासीनो यथावत्कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छिवमव्ययम्। हृत्पुण्डरीकान्तरसन्निविष्टम् स्वतेजसा व्याप्तनभोऽवकाशम् अतीन्द्रियं सूक्ष्ममनन्तमाध्यं ध्यायेत्परानन्दमयं महेशम्। ध्यानावधूताखिलकर्मबन्धश्चिरम् चिदानन्दनिमग्नचेताः षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कवचेन रक्षाम्। कवचम् मां पातु देवोऽखिलदेवतात्मा संसारकोपे पतितं गभीरे। तन्नाम दिव्यं वरमन्त्रमूलं धुनेतु मे सर्वमघं हृदि स्थम्। सर्वत्र मां रक्षतु विश्वमूर्तिर्ज्योतिर्मया नन्दघनश्चिदानन्दात्मा अणोरणीयानुरुशक्तिरेकः स ईश्वरः पातु भयादशेषात्। यो भूस्वरूपेण बिभर्ति विश्वं पायात्स भूमेर्गिरिशोष्ठमूर्तिः। योपां स्वरूपेण नृणां करोति सञ्जीवनम् सोवतु मां जलेभ्यः। कल्पावसाने भुवनानि दग्ध्वा सर्वाणि यो नृत्याति भूरिलीलः
सकालरुद्रोऽवतु मां दवाग्नेर्वात्यादि भीतेरखिलाच्छ तापात् प्रदीप्तविद्युत्कनकावभासौ विद्यावराभीतिकुठारवाणिः चतुर्मुख तत्पुरुषस्त्रीनेत्रः प्राच्यां स्थितां रक्षतु मामजस्रम् कुठारवेदाङ्कुशपाशशूल कपालढक्काक्षगुणान्ददानः चतुर्मुखो नीलरुचिस्त्रीनेत्रः पायादघोरो दिशि दक्षिणस्याम् कुन्देन्दुशङ्खस्फटिकावभासौ वेदाक्षमाला वरदाभयाङ्कः त्र्यक्षश्चतुर्वक्त्र उरुप्रभाव सद्योधि जातोऽवतु मां प्रतीच्याम् वराक्षमाला भयटङ्कहस्तः सरोजकिञ्जल्कसमानवर्णः त्रिलोचनच्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः वेदाभयेष्टाङ्कुशपाशटङ्क कपालढक्काक्षकशूलपाणिः सितद्युति पञ्चमुखोऽवतान्मामिशान ऊर्ध्वं परमप्रकाशः मूर्धानमव्यान्मम चन्द्रमौलिर्भालं ममाव्यादथ भालनेत्रः नेत्रे ममाव्याद्भगनेत्रहारी नासां सदा रक्षतु विश्वनाथः पायाच्छुती मे श्रुतिगीतकीर्तिः कपोलमव्यात् सततं कपाली वक्त्रं सदा रक्षतु पञ्चवक्त्रो जिह्वां सदा रक्षतु वेदजिह्वः कण्ठं गिरीशोऽवतु नीलकण्ठः पाणिद्वयं पातु पिनाकपाणिः स्कन्धौ वृषस्कन्धगतिश्च सोऽव्यात् पार्श्वद्वयं पातु सुरासुरेशः दोर्मूलमव्यान्मम धर्मबाहुर्वक्षस्थलम् दक्षमखान्तकोऽव्यात् ममोदरं पातु गिरीन्द्रधन्वा मध्यं ममाव्यान्मदनान्तकारी हेरम्बतातो मम पातु नाभिं पायात्कटिं धूर्जटिरीश्वरो मे ऊरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरो व्यात् जङ्घायुगं पुङ्गवकेतुरव्यात् पादौ ममाव्यात् सुरवन्द्यपादः महेश्वरः पातु दिनादियामे मां मध्ययामेवतु वामदेवः त्रिलोचन पातु तृतीययामे वृषध्वजः पातु दिनान्त्ययामे पायान्निषादौ शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीधे गौरीपति पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम् अन्तस्थितं रक्षतु शङ्करो मां स्थाणु सदा पातु बहिस्थितं मां तदन्तरे पातु पति पशूनां सदाशिवो रक्षतु मां समन्तात् तिष्ठन्तम व्याद्भुवनैकनाथ पायाद् व्रजन्तं प्रमथादिनाथः वेदान्तवेद्योऽवतु मां निषण्णं मामव्ययः पातु शिव शयानम् मार्गेषु मां रक्षतु नीलकण्ठ शैलादिदुर्गेषु पुरत्रयारिः अरण्यवासादिमहाप्रवासे पायान्मृगव्याध उदारशक्तिः कल्पान्तकाटोपपटुप्रकोपस्फुटाट्य हासोच्चलिताण्डकोशः घोरारिसेनार्णवधुर्निवारमहाभयाद्रक्षतु वीरभद्रः पत्यश्वमातङ्गघटावरूढ सहस्रलक्षायुतकोटिभीषणम् अक्षौहिणीनां शतमाततायिनां छिन्ध्यान्मृडो घोरकुठारधारया
निहन्तु दस्यून् प्रलयान् लार्चिर्ज्वा लत्रिशूलम् त्रिपुरान्तकस्य शार्दूलसिंहर्क्षवृक्षादिहिंस्रान् सन्त्रासयत्वीषधनुः पिनाकः दुःस्वप्नदुःशकुनदुर्गती दौर्मनस्य दुर्भिक्षदुर्व्यसन दुस्सह दुर्यशांसि उत्पाततापविषभीतिमसद्ग्रहार्ति व्याधींश्च नाशयतु मे जगतामधीशः। सहस्राक्षरमन्त्रः। ॐ नमो भगवते सदाशिवाय सकलतत्त्वात्मकाय सर्वमन्त्रस्वरूपाय सर्वयन्त्राधिष्ठिताय सर्वतन्त्रस्वरूपाय सर्वतत्त्वविदूराय ब्रह्मरुद्रावतारिणे नीलकण्ठाय पार्वतीमनोहरप्रियाय सोमसूर्याग्निलोचनाय भस्मोद्धूलितविग्रहाय महामणिमुकुटधारणाय माणिक्यभूषणाय सृष्टिस्थितिप्रलयकालरौद्रावताराय दक्षाध्वरध्वंसकाय महाकालभेदनाय मूलाधारैकनिलयाय तत्त्वातीताय गङ्गाधराय सर्वदेवाधिदेवाय षडाश्रयाय वेदान्तसाराय त्रिवर्गसाधनाय अनन्तकोटिब्रह्माण्डनायकाय अनन्तवासुकी तक्षक कर्कोटक शङ्खकुलिक पद्महापद्मेत्यष्ट महानागकुलभूषणाय प्रणवस्वरूपाय चिदाकाशाय काशदिक्स्वरूपाय ग्रहनक्षत्रमालिने सकलाय कलङ्करहिताय लोकैककर्त्रे सकललोकैकभर्त्रे सकललोकैकसंहर्त्रे सकललोकैकगुरवे सकललोकैकसाक्षिणे सकलनिगमगुह्याय सकलवेदान्तपारगाय सकललोकैकवरप्रदाय सकललोकैकशङ्कराय शशाङ्कशेखराय शाश्वतनिजावासाय निराभासाय निरामयाय निर्मलाय निर्लोभाय निर्मदाय निश्चिन्ताय निरहङ्काराय निरङ्कुशाय निष्कलङ्काय निर्गुणाय निष्कामाय निरुपप्लवाय निरवध्याय निरन्तराय निष्कारणाय निष्प्रपञ्चाय निःसङ्गाय निर्द्वन्द्वाय निराधाराय निरागाय निष्क्रोधाय निर्मलाय निष्पापाय निर्भयाय निर्विकल्पाय निर्भेदाय निष्क्रियाय निस्तुलाय निसंशयाय निरञ्जनाय निरुपमविभवाय नित्यशुद्धबुद्धपरिपूर्णसच्चिदानन्दाद्वयाय परमशान्तस्वरूपाय तेजोरूपाय तेजोमयाय जय जय रुद्र महारौद्र भद्रावतार महाभैरव कालभैरव कल्पान्तभैरव कपालमालाधर खट्वाङ्ग खड्ग चर्म पाशाङ्कुश डमरुष चापबाण गदाशक्ति भिन्दिपाल तोमर मुसल मुद्गर पाश परिघ शुण्डीशतग्निचक्राद्यायुध भीषणकर सहस्रमुख दंष्ट्राकरालवदन विकटाटहास विस्फारित ब्रह्माण्ड मण्डल नागेन्द्रकुण्डल नागेन्द्रहार नागेन्द्रवलय नागेन्द्रचर्मधर मृत्युञ्जय त्र्यम्बक त्रिपुरान्तक विश्वरूप विरूपाक्ष विश्वेश्वर वृषभवाहन विषविभूषण विश्वतोमुख सर्वतो रक्ष रक्ष मां ज्वल ज्वल महामृत्युमपमृत्यु भयं नाशय नाशय चोरभयमुत्सादयोत्सादय विषसर्पभयं शमय शमय चोरान्मारय मारय मम शत्रूनुच्चाटयोच्चाटय त्रिशूलेन विदारय विदारय
कुठारेण बिन्धि भिन्धि खड्गेन छिन्दि छिन्दि खड्वाङ्गेन विपोथय विपोथय मुसलेन निःशेषय निःशेषय बाणैः सन्ताडय सन्ताडय रक्षांसि भीषय भीषयाशेषभूतानि विद्रावय विद्रावय कूष्माण्डवेतालमारीच ब्रह्मराक्षसगर्णा सन्त्रासय सन्त्रासय मामभयं कुरु कुरु वित्रस्तं मामाश्वासयाश्वासय नरकमहाभयान्मान्मुद्धरोद्धर सञ्जीवय सञ्जीवय क्षुत्रुभ्यां मामाप्याय माप्यायय दुःखातुरं मामानन्दयानन्दय शिवकवचेन मामाच्छादयाच्छादय मृत्युञ्जय त्र्यम्बक सदाशिव नमस्ते नमस्ते। हलश्रुतिः वृषभौवाच इत्येतत्कवचं शैवं वरदं व्याहतं मया सर्वबाधाप्रशमनं रहस्यं सर्वदेहिनां यः सदा धारयेन्मर्त्यः शैवं कवचमुत्तमं न तस्य जायते क्वापि भयशम्भोरनुग्रहात् क्षीणायुः प्राप्तमृत्युर्वा महारोगहतोऽपि वा सद्य सुखमवाप्नोति दीर्घमायुश्च विन्दति सर्वदारिद्र्यशमनं सौमङ्गल्यविवर्धनं यो धत्ते कवचं शैवं स देवैरपि पूज्यते महापातकसङ्घातैर्मुच्यते चोपपातकैः देहान्ते मुक्तिमाप्नोति शिववर्मानुभावतः त्वमपि श्रद्धया वत्स शैवं कवचमुत्तमं धारयस्स मया दत्तं सद्यः श्रेयो ह्यवाप्यसि। सूत उवाच इत्युक्त्वा ऋषभो योगी तस्मै पार्थिवसूनवे ददौ शङ्खं महारावं खड्गं चारिनिषूदनम् पुनश्च भस्म सम्मन्त्र्य तदङ्गं परितोस्पृशत् गजानां षट्सहस्रस्य त्रिगुणस्य बलं ददौ भस्म प्रभावात् सम्प्राप्त बलैश्वर्यधृतिस्मृतिः स राजपुत्रः शुशुभे शरदर्क इव श्रिय तमाह प्राञ्जलिं भूयः स योगी नृपनन्दनम् एव खड्गोमय दत्तस्तपो मन्त्रानुभावितः शितधारमिमं खड्गम् यस्मै दर्शयसे स्फुटम् स सद्यो म्रियते शत्रुः साक्षान्मृत्युरपि स्वयम् अस्य शङ्खस्य निर्ह्रादं ये शृण्वन्ति तवाहिताः ते मूर्छिताः पतिष्यन्ति न्यस्तशस्त्रा विचेतनाः खड्गशंज्ञाविमौ दिव्यौ परसैन्यविनाशिनौ आत्मसैन्ये स्वपक्षाणां शौर्यतेजो विवर्धनौ एतयोश्च प्रभावेण शैवेन कवचेन च द्विषत्सहस्रनागानां बलेन महतापि च भस्मधारणसामर्थ्य शत्रुसैन्यं विजेष्यसि प्राप्य सिंहासनं पित्र्यं गोप्तासि पृथिवीमिमाम् इति भद्रायुषं सम्यगनुशास्य समातृकम् ताभ्यां सम्पूजितः सोऽथ योगी स्वैरगतिर्ययौ स्वस्ति श्रीस्कन्दपुराणे ब्रह्मोत्तरखण्डे शिवकवचस्तोत्रम्।